ओम श्री गुरुभ्यो नमः। ओम श्री गुरुभ्यो नमः। ओम श्री कृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः सांख्ययोगः। Today we are practicing 35th shlokam from chapter 2. Please repeat after me. Bhayadranaduparatam. भयाद्रनादुपरतम् Bhayadrana ana sound will come. Okay. Bhayadranaduparatam. भया भयाद्रणादुपरतम् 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 Mamsyam te. मंस्यं ते Mamsyam te tvam maharathaha. मंस्यन्ते त्वां महारथाः मंस्यन्ते त्वां महारथाः. मंस्यन्ते त्वां महारथाः. 3 times can you say? यस् मंस्यन्ते त्वां महारथाः मंस्यन्ते त्वां महारथाः मंस्यन्ते त्वां महारथाः. भयाद्रणादुपरतम्. भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः. मंस्यन्ते त्वां महारथाः भयाद् भयाद्रणादुपरतम्. मंस्यन्ते त्वां महारथाः. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः. Can you tell 3 times? One more time I repeat. भयाद्रणादुप भयाद्र भयाद्रणादुपरतम्. मन्स्यन्ते त्वां महारथाः. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः. 3 times. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः. येषां च त्वं बहुमतः. येषां च त्वं बहुमतः येषां च त्वं बहुमतः. येषां च त्वं बहुमतः 3 times. येषां च त्वं बहुमतः येषां च त्वं बहुमतः येषां च त्वं बहुमतः भूत्वा यास्यसि भूत्वा यास्यसि लाघवम्. लाघवम् भूत्वा यास्यसि लाघवम्. भूत्वा यास्यसि लाघवम् भूत्वा भूत्वा यास्यसि लाघवम्. भूत्वा यास्यसि लाघवम् भूत्वा यास्यसि लाघवम् भूत्या भूत्वा यास्यसि भूत्वा. ओके. भूत्वा यास्यसि. भूत्वा यास्यसि लाघवम् घ. Okay, that घ stressed one. Okay. भूत्वा यास्यसि लाघवम्. भूत्वा यास्यसि लाघवम् Okay. येषां च त्वं बहुमतः. भूत्वा यास्यसि लाघवम्. येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम् ये
येषां च त्वं बहुमतः ये भूत्वा यास्यसि लाघवम्। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। Two more times, can you tell? Yes. येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। यश य- येष येषां येषां च च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। Two times. येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः। भया भयाद्रणादुपरतं मन् मन्स्यन्ते त्वां महारथाः। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। Can you say three times? भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। भयाद्रणादुपरतं मन्स्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। Very good. Okay. One more time, we'll tell. Okay. भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः। येषां च त्वं बहुमतः भूत्वा यास्यसि लाघवम्। Very good. Okay. Please practice. ॐ सर्वश्लोकाक्षरदोषनिवारणम् एतत्फलं श्रीकृष्णपादारविन्दार्पणमस्तु। हरिः ॐ हरि ओं तत्सत्।